भृङ्गीच्छानटनोत्कटः करिमदग्राही स्फुरन्माधवाह्लादो नादयुतो महासितवपुः पञ्चेषु नाचादृतः सत्पक्षः सुमनो वनेषु स पुनः साक्षान्मदीये मनोराजीवे भ्रमराधिपो विहरताम् श्रीशैलवासी विभुः कारुण्यामृतवर्षिणम् घनविपद्ग्रीष्मच्छिदाकर्मठम् विद्यासस्य फलोदयाय सुमनः संसेव्यमिच्छाकृतिम् नृत्यद्भक्तमयूरमद्रिनिलयम् चञ्चज्जटामण्डलम् शम्भो वाञ्छति नीलकन्धर सदा त्वाम् मे मनश्चातकः आकाशेन शिखी समस्तफणिनाम् नेत्राकलापीनतानुग्राहि प्रणवोपदेशनिनदैः केकीति योगीयते श्यामाम् शैलसमुद्भवाम् घनरुचिम् दृष्ट्वा नटन्तम् मुदा वेदान्तोपवने विहाररसिकम् तम् नीलकण्ठम् भजे सन्ध्याघर्मदिनात्ययो हरिकराघातप्रभूतानकध्वानो वारिदगर्जितम् दिविषदाम् दृष्टिच्छटा चञ्चला भक्तानाम् परितोषबाष्पविततिर्वृष्टिर्मयूरी शिवा यस्मिन्नुज्ज्वलताण्डवम् विजयते तम् नीलकण्ठम् भजे आद्यायामित तेजसे श्रुतिपदैर्वेद्याय साध्यायते विद्यानन्दमयात्मने त्रिजगतः संरक्षणोद्योगिने ध्येयायाखिलयोगिभिः सुरगणैर्गेयाय मायाविने सम्यक्ताण्डवसम्भ्रमाय जटिने सेयम् नतिशम्भवे नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्षचिन्मूर्तये मायासृष्टजगत्त्रयाय सकलाम्नायान्तसञ्चारिणे सायम् ताण्डवसम्भ्रमाय जटिने सेयम् नतिशम्भवे नित्यम् स्वोदरपूरणाय सकलानुद्दिश्य वित्ताशया व्यर्थम् पर्यटनम् करोमि भवतः सेवाम् न जाने विभो मज्जन्मान्तरपुण्यपाकबलतस्त्वम् सर्वान्तरः तिष्ठस्येव हितेन वा पशुपते ते रक्षणीयोऽस्म्यहम् एको वारिजबान्धवः क्षितिनभो व्याप्तम् तमो मण्डलम् भित्त्वा लोचनगोचरोऽपि भवति त्वम् कोटिसूर्यप्रभः वेद्यः किन्न भवस्यहो घनतरम् कीदृग्भवेन्मत्तमः तत्सर्वम् व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव हंसः पद्मवनम् समिच्छति यथा नीलाम्बुदम् चातकः कोकः कोकनदप्रियम् प्रतिदिनम् चन्द्रम् चकोरस्तथा चेतो वाञ्छति मामकम् पशुपते चिन्मार्गमृग्यम् विभो गौरीनाथ भवत्पदाब्जयुगलम् कैवल्यसौख्यप्रदम् रोधस्थो यहृतश्रमेण पथिकश्छायान्तरोर्वृष्टितो भीतः स्वस्थगृहम् गृहस्थमतिथिर्दीनः प्रभुम् धार्मिकम् दीपम् सन्तमसाकुलश्च शिखिनम् शीतावृतस्त्वम् तथा चेतः सर्वभयापहम् व्रजसुखम् शम्भोः पदाम्भोरुहम् अङ्कोलम् निजबीजसन्ततिरयस्कान्तोपलम् सूचिका साध्वीनैज विभुम् लताक्षितिरुहम् सिन्धुः सरिद्वल्लभम्
प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयम् चेतो वृत्तिरुपेत्यतिष्ठति सदा सा भक्तिरित्युच्यते आनन्दाश्रुभिरातनोति पुलकम् नैर्मल्यतश्छादनम् वाचा शङ्खमुखे स्थितैश्च जठरा पूर्तिम् चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रक्षाम् भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकम् रक्षति मार्गावर्तितपादुका पशुपतेरङ्गस्य कूर्चायते गण्डूशाम्बुनिषेचनम् पुररिपोर्दिव्याभिषेकायते किञ्चिद्भक्षितमांसशेषकबलम् नव्योपहारायते भक्तिः किन्न करोत्यहो वनचरो भक्तावतंसायते वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनम् भूभृत्पर्यटनम् नमत्सुरशिरः कोटीरसङ्घर्षणम् कर्मेदम् मृदुलस्य तावकपदद्वन्द्वस्य किम् वोचितम् मच्छेतो मणिपादुका विहरणम् शम्भो सदाङ्गीकुरु वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटीरोज्ज्वलरत्नदीपकलिका नीराजनम् कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृताश्लेषम् भवानीपते यच्चेतस्तव पादपद्मभजनम् तस्येह किम् दुर्लभम् क्रीडार्थम् सृजसि प्रपञ्चमखिलम् क्रीडामृगास्ते जनाः यत्कर्माचरितम् मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणम् मच्चेष्टितम् निश्चितम् तस्मान्मामकरक्षणम् पशुपते कर्तव्यमेव त्वया बहुविधपरितोष बाष्पपूरस्फुटपुलकाङ्कितचारुभोगभूमिम् चिरपदफलकाङ्क्षि सेव्यमानाम् परमसदाशिवभावनाम् प्रपद्ये अमितमुदमृतम् मुहुर्दुहन्तीम् विमलभवत्पदगोष्ठमावसन्तीम् सदय पशुपते सुपुण्यपाकाम् मम परिपालय भक्तिधेनुमेकाम् जडता पशुता कलङ्किता कुटिलचरत्वम् च नास्ति मयि देव अस्ति यदि राजमौले भवदाभरणस्य नास्मि किम् पात्रम् अर्हसि रहसि स्वतन्त्रबुद्ध्या परिवसितुम् सुलभः प्रसन्नमूर्तिः अगणितफलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति आरूढभक्तिगुणकुञ्चितभावचापयुक्तैः शिवस्मरणबाणगणैरमोघैः निर्जित्य किल्बिषरिपून् विजयी सुधीन्द्रः सानन्दमावहति सुस्थिरराजलक्ष्मीम् ध्यानाञ्जनेन समवेक्ष्य तमः प्रदेशम् भित्त्वा महाबलिभिरीश्वरनाममन्त्रैः दिव्याश्रितम् भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिव ते कृतार्थाः भूदारतामुदवहद्यदपेक्षया श्रीभूदार एव किमतः सुमते लभस्व केदारमाकलितमुक्तिमहौषधीनाम् पादारविन्दभजनम् परमेश्वरस्य आशापाशक्लेशदुर्वासनादि भेदोद्युक्तैर्दिव्यगन्धैरमन्दैः आशाशाटीकस्य पादारविन्दम् चेतः पेटीम् वासिताम् मे तनोतु
कल्याणिनम् सरसचित्रगतिम् सवेगम् सर्वेङ्गितज्ञमनघम् ध्रुवलक्षणाढ्यम् चेतस्तुरङ्गमधिरुह्य चरस्मरारे नेतः समस्तजगताम् वृषभाधिरूढ भृङ्गीच्छानटनोत्कटः करिमदग्राही स्फुरन्माधवाह्लादो नादयुतो महासितवपुः पञ्चे